अथ सप्तश्लोकी दुर्गा शिव उवाच देवि त्वं भक्तसुलभे सर्वकार्यविधायिनी कलौ हि कार्यसिद्ध्यर्थमुपायं ब्रूहि यत्नतः देव्योवाच शृणुदेव प्रवक्ष्यामि कलौ सर्वेष्टसाधनम् मया तवैव स्नेहेनाप्यम्बा स्तुतिः प्रकाश्यते ॐ अस्य श्री दुर्गा सप्तश्लोकी स्तोत्रमन्त्रस्य नारायण ऋषेः अनुष्टुप्छन्दः श्रीमहाकाली महालक्ष्मी महा महासरस्वत्यो देवताः श्री दुर्गा प्रीत्यर्थं सप्तश्लोकी दुर्गापाठे विनियोगः ॐ ज्ञानिनामपि चेतांसी देवी भगवती सा बलादाकृष्य मोहाय महामाया प्रयच्छति दुर्गे स्मृता हरसि भीतिमशेषो स्वस्थैः स्मृता मतिमतेव शुभान् ददासि दारिद्र्य दुःखभयहारिणि का त्वदन्या सर्वोपकारकरणाय सदार्द्रचित्ता सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तु ते शरणागत दीनार्त परित्राणपरायणे सर्वस्यार्ति हरे देवी नारायणि नमोऽस्तु ते सर्वस्वरूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्रायि देवी दुर्गे देवी नमोऽस्तु ते रोगान शेषा नपहंचतुष्टा रुष्टा तु कामान् सकला न त्वामाश्रितानां न विपन्नराणां त्वामाश्रिताः प्रयान्ति सर्वा बाधा प्रशमनन् त्रैलोक्यस्य अखिलेश्वरी एवमेव त्वया कार्यमस्मद्वैर्विनाशनम् इति श्रीसप्तलोकी दुर्गा सम्पूर्णम् अम्बा माता की जय